अस्ते रुद्रमन्यवा उतो त ईश नमः नमस्ते अस्तु धन वाहुभ्या मुतते नमस्

शिवं बभूवते धनुः शिवं भुव धनुः शिवं बभुवनुः शिव शरव्यायातवतया नो रुद्रमृडय शिवा श

या नस्तनुवाशन्तमया गिरिशन्ता भिचाकसिः या नस्तनु

प्रथमो दैव्यो भिषक प्रथमो दैव्यो भिषक प्रथमो दैव्यो भिषक अध्यवो प्रथमो दैव्यो भिषक अध्यवो प्रथमो दैव्यो

असौयस्ताम्रो अरुण ऊत भभ्रुसु मङ्गलः असौ स्ताम्र अरुण ऊत भद्रसु मङ्गलः असौ রুদ্রা অক্ষুগ রুদ্রা দিচ্ছ রুদ্রা ये दीक्षेवागुम रुद्रभदीक्ष श्रिता सहस्रशो वै शागु हेड एमे श्रिता सहस्रशो वै शागुम हेड एमे श्रिता सहस्रशो पिता सहस्रशोवै शागुम शागु हेड श्रेता सहस्रशोवै शागुम वै शागु श्रेता सहस्रशोवै शागुम वै शागु मह असौ यो वसर्पति

ृयां विश्वा भूतानि सधुष्टोदयाः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अस्तु निलग्रीवा स्तु नीलग्रीवाय सहस्राक्षाय मीढुषे नमो स्तु नीलग्रीवाय सहस्राक्षाय मेढुषे नमो अथो ये अस्य सत्वानो हम तेभ्यो करम नमः अथो ये

शं धनुः कपर्दिनो विशल्यो बाणवागुम् ऊता विजं दन कपर्दिनो विशल्यो बाणवागुम् ऊता विजं दिनो

बभूवते धनुःस्ते रमेणष्टम हस्ते॒ भोवदे॒ धनुः तयास्मान स्मान्विश्वतस्त्वमयक्ष्मया

ृष नमस्ते अस्वायु ना धृष्णव उब्यात नमो बाहुभ्या तव धनने उबाभ्या

तवारे रे हितम् निधे हितोषु आ रेस्म निधे अथो यष्धि स्वारस्म निधि हित शंभवे नमः शंभ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवायत्र्यम भकाय त्रिपुरान्तकाय त्रिकाग्नि कालाय कालाग्नि रुद्राय नीलकंठाय मृत्युञ्जयाय सर्वेश्वराय सदा शिवाय श्रीमन्महादेवाय नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय देवायत्रम्भगायत्रिगुरु